पठति नरो यः सजयति साध्यं येषां हृदये गङ्गा भवति तेषां भवति सदा सुखमुक्ति मधुराकान्ता पञ्चटिकाभिः परमानन्दकलितललिताभिः गङ्गास्त्रोतमिदं भवसारं वाञ्छितफलदं विमलं सारं शङ्करसेवक शङ्कररचितं पठति सुखे समाइति च कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवां भवानी सहितं नमामि त्वमेव माता च पिता त्वमेव बन्धु च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव देव। एक बार प्रेम से बोलिए गंगा